येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमले शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्सपदेन वाचा मनं शरीरश्च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। अस्तु। क्षम्यतां। वृत्तौ भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसंग्रहः। इष्टुपसंख्यानवति विवृत शुद्धगण विवृतगूढ़सूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिर्यं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यम् एतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। अस्तु। पूर्वमस्माभिः किं किम् अधीतं? व्याकरणस्य शास्त्रम् अत्र अनुशासनं क्रियते। तत्र अनुशासनं शब्दानुशासनम् इति एतत् सर्वम् अधीत्य इदानीम् अयुगुण्डितसूत्रस्य आरम्भः करणीयः। तद् गतवर्गे कृतः, तत् पुनः आदितः अहम् अनुवर्तयामि। तत्र शब्दः किं भवति? शब्दस्य स्वरूपं किम् इति चेत् शब्दः वाचकः। किं वाचयति? अर्थं वाचयति। तर्हि अर्थः कः? अर्थः वाच्यः। वाच्यः अर्थः भवति, शब्दस्तु वाचकः तं द्योतयति। बुद्धौ स्थितम् अर्थं शब्दः द्योतयति। अतः शब्दः वाचकः। यः अर्थः प्रतिभासते बुद्धौ स अर्थः तावत् वाच्यः इति लोके व्यवहारः। वाच्यवाचकभावः शब्दार्थयोर्मध्ये व्यवस्थितः। एवं स्थिते अयं शब्दः, यः वाचकरूपः शब्दः वर्तते, स कीदृशम् अर्थं बोधयति इति जिज्ञासायां तत्र किम् उक्तम्? एकं निमिषम्। हरि ओम्, श्रूयते वा? आं महोदय। शब्दः वाचकः, अर्थस्तु वाच्यः इति दृश्यते वा एतत्? आं महोदय। आं दृश्यते। दृश्यते वा? अस्तु। शब्दः वाचकः, अर्थस्तु वाच्यः। एवं स्थिते शब्दः वाचकः अस्ति, परं कीदृशमर्थं वाचयति इति चेत् जातिरूपं वा व्यक्तिरूपं वा इति प्रश्नः। किमिदं जातिरूपः व्यक्तिरूपम् इत्युक्ते एकस्य शब्दस्य उच्चारणमात्रेण यः अर्थो बुद्धौ भासते सः जातिरूपः भवति। स जातिरूपः अर्थः, न तु व्यक्तिरूपः, अथवा व्यक्तिरूपः न तु जातिरूपः इति एवं द्वैविध्येन अर्थस्य बुद्धौ भासः भवति। स यथा लोके एवं व्यवहारः दृश्यते। लोके शब्दस्य उच्चारणमात्रेण यथा जनः गृहे वसति इति एकं वाक्यं पश्यामः। जनः गृहे वसति इत्युक्ते अयं जनः कीदृशः जनः इति चेत् जनजातिः इत्यर्थः। तत्र जनजातिः कुत्र वसति? गृहे वसति इत्यर्थः। जनः गृहे वसति इति वाक्ये जनशब्देन जनजातिः गृह्यते, न तु केवलः एकः व्यक्तिः। जनः इत्यत्र एकवचनं शब्दः खलु। एकवचनान्तस्य शब्दस्य प्रयोगेण कः अर्थो स्यात् बुद्धे इति चेत् बुद्धौ तावत् एकः
एकः व्यक्तिः अथवा एका व्यक्तिः स्यात् तत्र बुद्धौ, एकत्वविशिष्टः व्यक्तिः तत्र बुद्धौ भासेत, परन्तु तत्र जात्यवच्छिन्नः जनजातिः गृह्यते, न तु एकः जनः। एवं च शब्दस्य उच्चारणमात्रेण एकः एव व्यक्तिः भवति इति न, जात्यवच्छिन्नः स पदार्थः गृह्यते इति, जातिविशिष्टः सः अर्थः गृह्यते इति लोके व्यवहारः। एवमेव पुस्तके ज्ञानम् अस्ति इति चेत् तत्र किम् एकं पुस्तकं वा अथवा एकं ज्ञानं वा इति चेत् तत्र पुस्तकजातिः एवमेव ज्ञानस्यापि जातिरूपेण व्यवहारः। एवमेव बोधः भवति। लोके एकेन शब्देन जातेः भासः भवति। महोदय क्षम्यतां, स्क्रीन् न दृश्यते। स्क्रीन् न दृश्यते वा? इदानीं दृश्यते वा? न दृश्यते वा? ओहो, क्षम्यताम्। दृश्यते वा? आम्, अधुना दृश्यते। अधुना दृश्यते वा? जातिरूपोऽर्थः आम्, इदानीं दृश्यते वा? अस्तु, दृश्यते वा न वा? आम्, अधुना दृश्यते। अधुना दृश्यते वा? अस्तु। एवं शब्दस्य उच्चारणमात्रेण जातिरूपः अर्थः लोके व्यवहारे दृश्यते। एवं एकस्य शब्दस्य उच्चारणमात्रेण जातेः भासः भवति, न तु व्यक्तेः भासः इति। एवम् एकत्र क्वचित् उदाहरणार्थं तस्यैव गुरुरेव गतिः गुरुमेव भजे इति श्लोकं वयं सर्वे जानीमः। तत्र गुरुशब्देन कः अर्थः? एक एव गुरुः इति वा, अथवा सर्वे गुरवः इति वा? सर्वे गुरवः इत्येव तत्र तात्पर्यम्। अद्य ये गुरवः सन्ति, प्राचीनाः ये गुरवः आसन्, ते सर्वेषामपि अथवा अग्रे भविष्यमाणाः एते सर्वे अपि गुरूणां, सर्वेषां गुरूणां तत्र गुरुशब्देन तत्र अर्थः बुद्धौ भासते। एवमेव यथा गौः इति उच्चारयामः, एकं गां दृष्ट्वा अयं गौः इति वदामश्चेत् स एकां व्यक्तिं पश्यामः, एकां गो व्यक्तिं पश्यामः, तां दृष्ट्वा अयं गौः अथवा इयं गौः इति वदामश्चेत् तर्हि तत्र बुद्धौ भासः कीदृशः भवति इति चेत् एषा व्यक्तिः अथवा एतां गां व्यक्तिं दृष्ट्वा एतादृशाः सर्वे अपि गावः एव इत्येव खलु भासः भवति बुद्धौ। एकवारम् एकां गां दृष्ट्वा अन्यदा अन्यस्मिन् क्षेत्रे अन्यरूपां गां दृष्ट्वापि तत्र इयं गौः इत्येव व्यवहारः भवति खलु। कथमिदम् इति चेत् तत्र बुद्धौ तावत् गोजातिः प्रविष्टा, न तु गोव्यक्तिः। अवगम्यते वा? अतः यदा वयम् अन्यत्र गोव्यक्तीन् पश्यामः तर्हि तत्र सर्वत्र गावः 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 अथवा गौः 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 इति व्यवहारः सुलभः भवति। कुतः इति चेत् पूर्वं यदा वयम् एकां गां दृष्ट्वा अयं गौः इति वदनेन बुद्धौ कीदृशः अर्थः प्रविष्टः इति चेत् जातिरूपः अर्थः प्रविष्टः, गोत्वजातिः प्रविष्टः अस्माकं बुद्धौ। अतः तादृशाः
अन्याः व्यक्तयः यदा भवन्ति बुद्धौ अथवा दृष्टिगोचराः यदा भवन्ति तत्र सर्वत्र गौः इति बुद्धिः सुलभः जायते बुद्धौ। नो चेत् यदि व्यक्तिरूपः अर्थः एव बुद्धौ भासते चेत् एकं गो व्यक्तिं दृष्ट्वा अयं गौः इति वदामश्चेत् तर्हि तदेव सर्वत्र भवेत् गोपदार्थे रूपेण। अन्यत्र अन्यरूपा यदि गौः भवति चेत् तर्हि तत्र गोव्यक्तेः भासः बुद्धौ न स्यात्। अतः उच्यते शब्दः यदस्ति सः जातिरूपमर्थं बोधयति बुद्धौ। इति सर्वदा एवमेव इति नास्ति, क्वचित् व्यक्तिरूपमपि बोधयति। उदाहरणार्थम् अग्रे पश्यामः। बालिका फलं गृह्णाति इति वदामः। बालिका फलं गृह्णाति, अत्र किं फलजातिं गृह्णाति वा इति चेत् न, एकमेव व्यक्तिं फलव्यक्तिं गृह्णाति इत्यर्थः। एकमेव फलं तत्र विवक्षितं, न तु फलजातिः। तत्र जातेः ग्रहणं नैव सम्भवति। एवमेव राकेशः पर्वतं रोहति, पर्वतारोहणं करोति एकः। तत्र आरोहणम् एकस्य पर्वतस्य सम्भवति, न तु सर्वेषां पर्वतानाम्। एकस्य पर्वतस्य रोहणं सम्भवति इति कृत्वा अत्र एकः पर्वतः विवक्षितः। तत्र राकेशः इति एकः एव वृषः, पर्वतम् इति एकमेव पर्वतं, पर्वतं रोहति इत्यत्र पर्वतशब्देन एकः एव पर्वतः विवक्षितः, न तु सर्वे पर्वताः। एवं च शब्दः उभयरूपः वर्तते, जातिरूपश्च व्यक्तिरूपश्च। यथा शब्दः एवं वर्तते एवमेव वर्णानां विषये अपि वर्तते। यथा शब्दः जातिरूपः व्यक्तिरूपः इति वर्तते एवं वर्णानां विषये अपि वर्तते। अयं क्रमः। वर्णानां विषये अपि जातिव्यक्तिपक्षभेदः वर्तते। वर्णाः इत्युक्ते के ते वर्णाः? ध्वनिरूपाः वर्णाः। अ आ इ ई उ ऊ इति एते सर्वे वर्णाः सन्ति खलु। एतेषां वर्णानामपि यत्र यत्र उच्चारणं भवति तत्र अ इत्युच्चारणेन किम् अकारव्यक्तेः अथवा अकारजातिः अत्वजातेः वर्ण उच्चारणं क्रियते, अत्वजातेः बोधः भवति इत्येवं रूपेण जातिः अथवा व्यक्तिः इति भागद्वयेन तत्र वर्णेन वर्णादर्थस्य अवगतिर्भवति। वर्णानां मध्ये अपि जातिव्यक्तिपक्षः भिद्यते। एवं जातिः या भवति सा एका एव भवति। उदाहरणार्थं गोत्वजातिः इति वदामश्चेत् गोत्वजातिः कीदृशा वर्तते इति चेत् एका एव वर्तते, एका एव गोजातिः। व्यक्तयः भिन्नाः सन्ति, परन्तु जातिः तावत् एका एव भवति, सदा एवमेव भवति। सा नित्या च भवति। एकस्य गोः हननानन्तरमपि अथवा एका गौः मृता चेदपि भवति, तदापि गोत्वजातिः अवच्छिन्ना भवति, सा जातिः तिष्ठत्येव। इति जातेः विवेकः। एका जातिः भवति, सा च नित्या भवति। अन्यः व्यक्तिपक्षे व्यक्तयः अनन्ताः भवन्ति। शब्दोच्चारणमात्रेण फलं यच्छति, अथवा बालकाय फलं देहि, पुस्तकं पठतु, अथवा शालां गच्छतु इत्यत्र सर्वत्र एकेन शब्देन एकस्यैव अर्थस्य बोधः भवति। परन्तु ते अनन्ताः भवन्ति, व्यक्तयः अनन्ताः भवन्ति। एवं रूपेण क्रमः विद्यते। प्रत्याहारसूत्रेषु ऐवुण् ऋल् एवं अयोच् इति सूत्रं पश्यामः। तत्र ऐवुण् इत्यत्र सूत्रे कीदृशम् अर्थं तत्र बोधयितुम् इच्छति सूत्रकारः? ऐवुण् इति सूत्रे अकारः कीदृशः अकारः? किं जातिबोधको वा व्यक्तिबोधको वा इति प्रश्नः आयाति। यतोहि लोके उभयथा शब्दानां दर्शनात् व्यक्तिरूपम् अर्थं बोधयति शब्दः, एवमेव जातिरूपं च अर्थं बोधयति शब्दः, तादृशः सामर्थ्यवान् भवति शब्दः। एवं स्थिते वर्णानामपि विषये तस्य दर्शनात्, तादृशस्य अर्थद्वयरूपस्य दर्शनात् अत्र ऐवुण् ऋल् इति सूत्रेषु
ये वर्णाः उपदिश्यन्ते सूत्रकारेण ते वर्णाः किं जातिरूपमर्थं बोधयन्ति वा अथवा व्यक्तिरूपमर्थं बोधयन्ति वा इति प्रश्नः आयाति। उच्यते उभयम् इत्यर्थः। इत्युक्ते अ इत्युच्चारणेन अत्वजातिः, अयुण् इत्यत्र अकारः वर्तते खलु, स अकारः अत्वजातिं बोधयति। एवम् इ इत्युक्ते इत्वजातिम्, इत्वजातिः, उ उत्वजातिः, ऋ ऋत्वजातिः, लृ लृत्वजातिः, एवं रूपेण वर्णानां जातिनिर्देशः क्रियते। वर्णजातिः एवम् एवमेव यदि अकारं व्यक्तिं पश्यामश्चेत्, व्यक्तिरूपेण पश्यामश्चेत् अकारः अयुण् इत्यत्र अकारः अकारं व्यक्तिः, इकारं व्यक्तिः, उकारं व्यक्तिः इत्येवं रूपेण तेन किं किं प्रयोजनं भवति, कथं कथं तस्य उपयोगः, नाम जातिपक्षे कथम् अर्थः करणीयः, कथं व्यक्तिपक्षे अर्थः करणीयः इति अग्रे पश्यामः। परन्तु एतावत् अत्र अवधेयं किम् इति चेत् अयुण् इति सूत्रे अकारः जातिरूपोऽपि वर्तते, व्यक्तिरूपश्च वर्तते। एकः शब्दः उभयरूपेणापि तत्र अर्थं बोधयितुं समर्थः। दृश्यते वा? आं महोदय। एवं च स्थिते अयुण् इत्यत्र अत्वजातिः वर्तते। अयुण् इति सूत्रे अत्वजातिः वर्तते। अत्वजातिः इत्युक्ते अ इत्युक्ते सर्वत्र विद्यमानाः अकाराः अत्व रूपेण अत्र उपदिश्यते। उदाहरणार्थं पठति, हसति, लिखति, अठति, गच्छति, करोति, अच्युतः, रामः, गगनम्, एतेषु सर्वेषु विद्यमानाः अकाराः अत्वम् इति रूपेण अ इत्युक्ते अत्वम्। एतेषु विद्यमानाः ये अकाराः सन्ति तस्य अत्वस्य निर्देशः अयुण् इति सूत्रे कृतः, अ इति सूत्रे। अवगतं वा? अयुण् सूत्रे योऽयम् अकारः वर्तते स अत्वजातिप्रतिरूपकः, अत्वजातिं बोधयति। अत्वजातिः कुत्र वर्तते? अयुण् इत्यत्र अकारः वर्तते, स अत्वजातिं बोधयति। अत्वजातिः कुत्र कुत्र अस्ति इति चेत् पठति इत्यत्र अत्वमस्ति, प इत्यत्र अकारः, ठ इत्यत्र अकारः, हसति इत्यत्र हकारे अकारः, सकारे च अकारः, लिखति इत्यत्र हकारोत्तरः अकारः। एवं कृत्वा सर्वत्र विद्यमानाः अकाराः अत्वम् इति रूपेण सन्ति। तस्य अत्वस्य निर्देशः अयुण् इति सूत्रे कृतः। केवलं जातिः स्वतन्त्रतया नैव तिष्ठति। जातिः कुत्र भवति इति चेत् व्यक्तौ तिष्ठति। जातिः तस्य पृथक् अवस्थानं नास्ति। जातिः सदा व्यक्तिमध्ये तिष्ठति। विना व्यक्तिं तत्र जातेः नैव उपस्थितिर्भवति। अतः व्यक्तिः अकारव्यक्तिः, परन्तु तस्य प्राधान्येन निर्देशः नास्ति। तस्य प्राधान्यं तावत् जातेः एव। अवगतं वा? अयुण् सूत्रे अकारः अत्वजातिबोधकः, न तु अकारव्यक्ति इत्यर्थः। आचार्य, अभिव्यक्तिः इत्युक्ते जातेः अभिव्यक्तिः कथं भवति, जातिः कथं भासते, नाम जातिः इत्युक्ते गोत्वजातिं वदामः। गो मध्ये गौः इति पदार्थः कुतः इति चेत् गोत्वजातिः तस्यां वर्तते इति कारणेन अयं गौः।
गोत्वं तस्मिन् अस्ति, तस्मिन् पदार्थे गोत्वम् अस्ति, अतः अयं गौः। पुस्तकत्वम् अस्मिन् अस्ति, अतः इदं पुस्तकम्। मम हस्ते एकं पुस्तकं वर्तते, भवतां पार्श्वे अपि एकं पुस्तकं वर्तते। मम हस्ते यत् पुस्तकं तदेव पुस्तकं, भवतां पार्श्वे यदस्ति तद् पुस्तकं न इति वक्तुं नैव शक्नोमि। कुतः? पुस्तकत्वम् उभयत्र वर्तते खलु। पुस्तकत्वं तत्र समानं वर्तते। पुस्तकत्वं यदस्ति तत् पुस्तकत्वं पृथक् दर्शयितुं न शक्यते। तत् पुस्तकत्वं पुस्तके वर्तते। पुस्तकम् इति व्यक्तिः, स पदार्थः। पदार्थरूपः कश्चित् भवति, तस्मिन् पदार्थे जातिः समाविष्टा भवति। स पदार्थः व्यक्तिः इति रूपेण कथ्यते। पदार्थः इत्यपि वक्तुं शक्यते, व्यक्तिः इत्यपि वक्तुं शक्यते। जो जाति है वो बिना व्यक्ति से वो उपस्थापित नहीं हो सकती। कोई एक आधार उसका होना चाहिए। बिना कोई व्यक्ति का जाति का कोई अवस्थान नहीं है, कोई स्थान नहीं है। जाति अपने आप प्रकट नहीं हो सकती है। वो जाति को दिखाने के लिए एक पदार्थ का वहां पर आवश्यकता होती है। वो पदार्थ जो है उसको व्यक्ति कहते हैं, परंतु वो मुख्यतया वो व्यक्ति को निदर्शन करना तात्पर्य नहीं होता है। उसके अंदर का जो जाति है, जिस कारण उस व्यक्ति को हम उस नाम से हम जानते हैं। जैसे गो, ये जो शब्द का उच्चारण करते हैं गौः, उस गौः का शब्द उच्चारण उस पदार्थ में क्यों कर रहे हैं? क्योंकि हमें उस पदार्थ के अंदर गोत्व जाति का दर्शन हो रहा है। वहां कहने का तात्पर्य गोत्व जाति है, परंतु हम बिना एक पदार्थ का हम गो जाति को वैसे आसमान में दिखा नहीं सकते उसको। ये देखिए, ये गोत्व जाति होती है, इसको हमने इस गो में आरोपित किया है, तो ये जो पदार्थ है ये अब गौ बन गया है, ऐसा नहीं बोल सकते। एक व्यक्ति जो है वो व्यक्ति होता है वहां पर, परंतु उस व्यक्ति के अंदर उस धर्म का वहां पर होना जो है वो विवक्षित होता है। जैसे हम गौ व्यक्ति नहीं, बल्कि हम उस गौ जाति को बतलाने जाते। मुख्य तात्पर्य जो है वो गो जाति को प्रदर्शित करना होता है, गो व्यक्ति को नहीं। तो वैसे यहाँ भी अयवुण सूत्र में जो अकार है वो अत्व जाति का प्रतिपादक है। वो लोक में जितने भी अकार का उच्चारण हो रहा है उन सब में पठति, गच्छति, लिखति इत्यादि, या रामः, कृष्णः, वासुदेवः, इन सारे जितने भी लोक में व्यवहार होने वाले जितने भी शब्द हैं, उन सभी शब्दों में जो अकार है, अत्व है, उस अकार का जो अत्व है उसको दर्शाने के लिए यहाँ पर अयवुण सूत्र में अकार का उपस्थापन किया है। उन सभी अकारों का जो अत्व है, अत्व धर्म जो है, उसको उस अत्व जाति को यहाँ पर अयवुण सूत्र में स्थापित किया है। ये अत्व जाति है। ये अकार व्यक्ति नहीं है, क्योंकि पठति में दो अकार है, हसति में दो अकार है, अटति इस शब्द में दो अकार हैं, गगनम इसमें तीन अकार हैं, अजहा इसमें दो अकार हैं। ऐसे जितने भी आप शब्द देखते जाएंगे, इसमें जितने भी आकार मिलेगा वो अलग अलग व्यक्ति होगा। एक या अलग अलग व्यक्ति आकार हैं तो दो दो आकार हैं, तीन तीन आकार हैं। जितने भी संसार के आकार हैं वो सारे आकारों को वहां पर उपस्थित करेंगे, वो तो संभव नहीं है। तो हम क्या कर सकते हैं? तो उस सारे आकारों का जो समान धर्म, जो अत्व है, उसको हम जातीय रूप से लेकर के यहाँ पर अयवुण सूत्र में निर्देश कर देते हैं। लोके ये अकाराः सन्ति, विद्यमानाः अकाराः अनन्ताः सन्ति, तेषाम् अनन्तानाम् अकाराणाम् अ अ अ अ इति कृत्वा सर्वेषां निर्देशः कर्तुं नैव शक्यते। अतः किं कृतं सूत्रकारेण? अत्वजातिं परिगृहीत्वा एतेषु शब्देषु विद्यमानाः ये अकाराः, तस्मिन् अकारे या अत्वजातिः, तां जातिमत्र निर्दिशामि
इति कृत्वा अत्वजातिं निर्दिशति ऐवुण् सूत्रे अकारे। अवगम्यते अवगम्यते। अवगतं वा? तर्हि अत्वम् इत्युक्ते किं किम् अस्ति अत्वे इति चेत् आ इति दीर्घोऽपि वर्तते, आ इति प्लुतोऽपि वर्तते, अ इति उदात्तोऽपि वर्तते, अ इति अनुदात्तोऽपि वर्तते, अनुदात्तगुणयुक्तः अपि अकारः, स्वरितगुणयुक्तोऽपि अकारः, सानुनासिकः, निरनुनासिकः इति अकारस्य ये केचन भेदाः सन्ति ते सर्वे अपि अत्वेन निर्दिशते। तेषां सर्वेषामपि निर्देशः अत्वेन जायते। अवगतं वा? अकारस्य ये केचन भेदाः सन्ति, ह्रस्वः, दीर्घः, प्लुतः, उदात्तः, अनुदात्तः, स्वरितः, सानुनासिकः, निरनुनासिकः इति कृत्वा ह्रस्वस्य भेदाः, दीर्घस्य भेदाः, प्लुतस्य भेदाः ये केचन सन्ति भेदाः अत्वस्य, तेषां सर्वेषाम् अत्र अत्वम् अत्वमात्रनिर्देशेन तेषां सर्वेषां समावेशः जायते। कुतः इत्युक्ते आ इत्यत्रापि अत्वं वर्तते, दीर्घेपि अत्वं वर्तते, प्लुतेपि अत्वं वर्तते, उदात्तेपि अत्वं वर्तते। तर्हि अत्र भेदः कुतः इति चेत् अत्र दीर्घः कालकृतः भेदः, दीर्घप्लुतयोर्मध्ये कालकृतः भेदः, उदात्तानुदात्तस्वरितेषु किञ्चित् स्थानकृतं वैषम्यं, सानुनासिक निरनुनासिक इत्यत्रापि तादृश एव कश्चन भेदः। एवं च कृत्वा अल्पे भेदाः सन्ति, अल्पः भेदाः सन्ति, परन्तु अत्वं तु तत्र तदवस्थमेव वर्तते खलु। सर्वत्र अत्वं तु वर्तते एव। अतः अत्र अकारोच्चारणमात्रेण ऐवुण् सूत्रे अकारः निर्दिश्यमानः अत्वजातिं बोधयति। एवम् इत्वजातिम् इकारः, उत्वजातिम् उकारः, एवं सर्वे अपि वर्णाः अत्र ये पाणिनीय प्रत्याहारसूत्रे अथवा माहेश्वरसूत्रे ये वर्णाः सन्ति ते सर्वे जातिरूपकाः। उदाहरणार्थं हयवरट् इति सूत्रं पश्यामः। हयवरट् इत्यत्र योऽयं हकारः वर्तते, सः हकारः सर्वत्र विद्यमानानां हकाराणां तत्र जातित्वरूपम् अर्थं बोधयति। हत्वजातिं, हकारजातिम् इति। तेन हा हा हू हू इति शब्दयोर्मध्ये ये हकाराः सन्ति तेषामपि अत्र सङ्ग्रहः भवति। हसति इत्यत्र हकारस्य हयवरट् इति सूत्रस्य हकारेण सह साम्यं भवति। कुतः? हकारजातिः तत्र निर्दिश्यते। अवगतं वा? अवगतम् अवगतम्। सो एवं च अत्वजातेः निर्देशः ऐवण् इति सूत्रे किं भवति? एवं च ऐवण् इति सूत्रे जातिपक्षे अयम् अकारः पश्यामः। ऐवण् सूत्रे एवम् अकारः वर्तते, सः जातिरूपम् अर्थं बोधयति। तेन अण् इति संज्ञा कस्य भवति? अत्वजातेः अण् इति संज्ञा भवति। ऐवण् इति सूत्रे अकारस्य अण् इति संज्ञा वर्तते इति पश्यामः। ऐवण् इति सूत्रेण किं भवति? नकारेण सह अकारस्य संज्ञा भवति खलु। अकारस्य अन्तिमेन इता सह मध्यपतितानां तन्मध्यपतितानाम् अण् इति संज्ञा भवति इति कृत्वा अण् इति संज्ञा भवति इति पश्यामः। तर्हि अकारस्य अण् इति संज्ञा इति चेत् अत्वजातेः एव अण् इति संज्ञा भवति। अत्वजातेरेव अण् इति संज्ञा भवति इति कृत्वा ऐवण् इति सूत्रे अकारः पठितः। एवम् अन्यस्मिन् पक्षे यथा अकारः अत्वजातिप्रदर्शकः ऐवण् इति सूत्रे, एवमेव व्यक्तिपक्षेपि तथैव अर्थः करणीयः। यतोहि ऐवण् सूत्रे योऽयम् अकारः जातिरूपमर्थमपि बोधयति, व्यक्तिरूपमर्थम् अपि बोधयति इति कृत्वा उभयथा सूत्रनिर्देशः कृतः सूत्रकारेण अथवा आचार्येण। ऐवण् इति सूत्रे अकारः द्विरूपः, नाम जातिरूपः अपि व्यक्तिरूपश्च एवं रूपेण तत्र उभयोः निर्देशं कृतवान्। व्यक्तिपक्षे किं कथं भवति? अयम् अकारः सः प्रत्येकः, क्षम्यताम्,
योऽयम् अकारः वर्तते सः अकारः जातिरूपं यथा बोधयति एवं व्यक्तिरूपमपि बोधयति। कुतः? उभयथा निर्देशः सूत्रकारेण कृतः। जातिः शब्दस्य अर्थः जातिः शब्दस्य अर्थः व्यक्तिः इति उभयता स्वीकारेण उभयता अर्थं स्वीकृत्य सूत्रकारेण अथवा माहेश्वरेण तत्र ऐवनित्यसूत्रे अकारः पठितः। यदि जातिपक्षे अकारव्यक्तिः इत्यस्मिन् अर्थे कथं भवति? अकारव्यक्तिः अयम् अकारः ऐवुण् इत्यत्र एकः अकारः अकारव्यक्तिः। तत्र किं भवति? पठति इत्यत्र अन्यः अकारः, प इत्यत्र एकः स्वतन्त्रः अकारः, ठ इत्यत्र अकारः स्वतन्त्रः अकारः, हसति इत्यत्र अकारः स्वतन्त्रः अकारः। एवं सर्वत्र ये विद्यमानाः अकाराः सन्ति ते सर्वे स्वतन्त्राः सन्ति, अनन्ताः व्यक्तयः। तर्हि ऐवुण् इति सूत्रे योऽयम् अकारः वर्तते सोऽपि स्वतन्त्रः भवति। तर्हि अस्य अकारस्य अण् संज्ञा भवति चेत् हसति, पठति, लिखति, अटति इत्यादिषु ये अकाराः सन्ति तेषामपि अण् संज्ञा भवति वा? इदानीम् अकारव्यक्तेः अण् इति संज्ञा भवति इति पश्यामः। ऐवुण् इति सूत्रे अकारः वर्तते, स अकारः अण् इति संज्ञां लभते। ऐवुण् इति सूत्रे योऽयम् अकारः वर्तते सः अण् इति संज्ञां लभते अथवा अक् इति संज्ञां लभते इति पश्यामः, अथवा अच् इति संज्ञां लभते इति पश्यामः। सोऽयम् अण् संज्ञकः अकारः कः इति चेत् ऐवुण् सूत्रस्थः अकारः एव, न तु अन्यत्र विद्यमानः अकारः इति व्यक्तिपक्षे अर्थः स्यात्। खलु? सर्वे अवगच्छन्ति वा? व्यक्तिपक्षे किं भवति? पृथक् व्यक्तिः भवति। उदाहरणार्थं यदा तत्र दृष्टम् अस्माभिः, किं बालिका फलं गृह्णाति, तत्र एकमेव फलं तस्याः बालिकायाः हस्ते यत् फलमासीत् तदेव फलं, मम हस्ते यत् फलमस्ति तद् न, तदेव फलं यद् बालिकायाः हस्ते वर्तते तदेव फलं विवक्षितं भवति। फलशब्देन तस्यैव फलस्य ग्रहणं भवति। क्षम्यताम्। मध्ये मध्ये पुनः गच्छति। दृश्यते वा? दृश्यते। ऐवुण् इति सूत्रे योऽयम् अकारः वर्तते सः अकारः पृथगेव अस्ति। सः अकारव्यक्तिः भवति, एकः व्यक्तिः अकारव्यक्तिः। अन्यत्र यदि गच्छामः, यदि रामः इत्यत्र अकारं पश्यामश्चेत् मकारोत्तरः अकारः सः भिन्नः एव अकारः। ऐवुण् सूत्रे अकारः भिन्नः, रामः इति सूत्रे रामः इति शब्दे अकारः भिन्नः, कृष्णः इत्यत्र अकारः भिन्नः, अच्युतः इत्यत्र अकारः अच्युत इत्यत्र आदौ विद्यमानः अकारः अन्ते विद्यमानः अकारः इति द्वौ अकारोतौ भिन्नौ। गगनम् इत्यत्र अकारत्रयाणां तावत् भिन्नता। एवं सर्वेषां भिन्नभिन्नानाम् अकाराणां ग्रहणं भवति यदा व्यक्तिपक्षे। तर्हि ऐवुण् सूत्रे यदि अकारस्य अण् इति संज्ञा भवति चेत् लोके विद्यमानानां सर्वेषामपि अकाराणां सा संज्ञा भवति वा इदानीम् इति चेत् नैव शक्यते। कुतः इति चेत् अ इत्युक्ते अकारव्यक्तिः। या व्यक्तिः तत्र ऐवुण् सूत्रे पठितः स एव व्यक्तिः सर्वत्र वर्तते इति नास्ति। यदि जातिरूपेण परिग्रहणं क्रियते चेत् तर्हि संभाव्यते सर्वत्र अत्वजातिः अत्वजातिः अत्वजातेः अण्संज्ञा कृता, अतः सर्वत्र विद्यमानानाम् अकाराणां तावत् अत्वजातित्वावच्छिन्नत्वात् सर्वेषां तेषां सुलभेन तत्र
अण्संज्ञा सिद्धा भवति। परन्तु यदा अकारव्यक्तिं पश्यामश्चेत्, अकारव्यक्तेः निर्देशश्चेत् अत्र, तर्हि भिन्नत्वात् अकारव्यक्तीनां तावत् किं भवति, ऐवन् सूत्रे अकारः स एव अण्संज्ञां लभते। रामः, कृष्णः, वासुदेवः एतेषु विद्यमानानाम् अकाराणाम् अण् संज्ञापि नास्ति, अच् इति संज्ञापि नास्ति, तर्हि दोषाय खलु भवति। अतः किं कृतम् इति चेत् ऐवुण् इति सूत्रे अकारः व्यक्तिरूपः सत्यं, परन्तु कीदृशः अयम् इति चेत् सर्वेषां प्रतिरूपकः अथवा अनुकरणरूपः। पठति, लिखति, हसति इत्यादिषु ये अकाराः सन्ति, अ अ अ अ अ अ अ इति, तेषां सर्वेषाम् अकाराणां प्रतिरूपकः अ अ अ इति योऽयम् अकारः, इ इ इ इ इ इति योऽयम् इकारः इति व्यक्तिपक्षे कथं। एवं च ऐवुण् इति सूत्रे योऽयम् अकारः वर्तते, व्यक्तिपक्षे कीदृशः सः इति चेत् अकारः अयं प्रतिरूपः अथवा अनुकरणरूपः, सर्वत्र विद्यमानानाम् अकाराणाम् अनुकरणं करोति। अनुकरणस्य कः अर्थः, अनुकार्यः अर्थः। इदानीं पठति इत्यत्र अकारः वर्तते खलु, पठ इति अकारद्वयं वर्तते, तेषां द्वयोरपि अकारयोः अ अ इति कृत्वा अ अ अ इति अ। एकं निमिषम्, एवं च अकारः यः लोके सर्वत्र विद्यमानः सन्ति अकाराः, तेषां सर्वेषाम् अनुकरणं क्रियते। अ अ अ अ अ इति सर्वेषाम् अकाराणाम् अनुकरणरूपः अयम् ऐवुण् सूत्रे अकारः। अनुकरणस्य कः अर्थः, अनुकार्यः अर्थः। एवं च जातिपक्षे अपि अत्वजातिनिर्देशेन सर्वेषाम् अकाराणाम् अण् इति संज्ञा क्रियते। एवं व्यक्तिपक्षे अपि, व्यक्तिपक्षे किं क्रियते, ऐवुण् इति सूत्रे अकारः सर्वेषाम् अकाराणाम् अनुकरणरूपः अथवा प्रतिरूपकः अयम् अकारः। अतः अस्य अकारस्य उच्चारणेन अनुकार्यरूपाः सर्वे अपि अकाराः सङ्गृह्यन्ते। अनुकरणस्य यदि काचित् संज्ञा क्रियते, अत्र योऽयम् अकारः अस्ति ऐवुण् सूत्रे अकारः, स अनुकरणरूपः। अस्य यदि संज्ञां क्रियते, अस्य अकारस्य अण् इति संज्ञा चेत् क्रियते, सा अण् संज्ञा कस्य भवति, इदानीम् अनुकार्यरूपाणां सर्वेषामपि, लोके विद्यमानानां सर्वेषामपि अकाराणाम् अण् इति संज्ञां कारयति, बोधयति। एवं कृत्वा तत्र व्यवस्था कृता। अवगतं वा? तो यहाँ पर जो आकार है वो उसका अनुकरण रूप आकार है। यदि व्यक्ति पक्ष को लेते हैं हम लोग कि आकार के उच्चारण मात्र से एक आकार व्यक्ति, इस आकार से एक आकार ग्रहण किया जाएगा, दूसरे आकार नहीं, ऐसा अर्थ व्यक्ति पक्ष में होता है। एक आकार के उच्चारण मात्र से एक ही आकार का ग्रहण होता है, दूसरे आकारों का ग्रहण नहीं होता, उसी आकार का ग्रहण होगा। तो ऐवुन में जो आकार है वो किस आकार का ग्रहण करवाएगा फिर? अगर इस आकार को हम अण् संज्ञा करेंगे तो दूसरे आकारों का अण् संज्ञा नहीं होगी, केवल ऐवुन सूत्र में पठित आकार का ही ग्रहण हो सकता है अण् संज्ञा से, तो इससे कोई लाभ नहीं है। तो हम सूत्रकार ने क्या किया है, लोक में जितने भी आकार उच्चारित होते हैं उन सभी आकारों का एक अनुकरण कर दिया है ऐवुन सूत्र में आकार द्वारा। ऐवुन का जो आकार है वो अनुकरण रूप आकार है। किसका अनुकरण कर रहा है? वो जितने भी लोक में आकार उच्चारित हो रहे हैं उन सभी आकारों का एक अनुकरण रूप व्यवहार कर दिया ऐवुन सूत्र में। तो अनुकरण का क्या अर्थ होता है? अनुकरण का स्वयं कोई अर्थ नहीं होता, अनुकरण का अर्थ अनुकार्य होता है।
अ इति योयम अकारः, अ इति अकारः, अ इति अकारः। तो जितने भी अ करके जितने भी अकार थे उन सब का ये अनुकरण है अ। तो इसको हम अण्निति संज्ञा कर देंगे, अन्न ऐसे संज्ञा कर देंगे, या अच संज्ञा दे देंगे, या अक इक, ऐसे जितने भी हम संज्ञा दे के चले जाएंगे तो वो अनुकरण को संज्ञा देने से अनुकार्य को वो संज्ञा प्राप्त हो जाती। तो हम लोक में जितने भी अकार है उसको हम अच इस नाम से पुकार सकते हैं। लोक में जितने भी अकार हैं उसको अक इस रूप से जान सकते हैं। क्यों? क्योंकि यहाँ जो अयुण सूत्र में जो अकार है वो स्वयं अकेला अकार नहीं है, वो प्रतिरूपक अकार है, उन सभी अकारों का ये प्रातिनिध्य कर रहा है। तो इस रूप से अयुण सूत्र में अकारों का या वर्णों का जाति रूप और व्यक्ति रूप, इन दोनों अर्थों से उसका निर्देश किया है। जाति रूप से ले लेंगे तो अत्व जाति का निर्देश किया है, व्यक्ति रूप से लेंगे तो यहाँ पर अनुकरण रूप, अनुकरण द्वारा अथवा उन सभी के प्रतिनिधि आकार का निर्देश किया है, वर्णों का निर्देश किया है। तो ये व्यवस्था है। तो एवं च जाति पक्षे व्यक्ति पक्षे च सूत्राणाम अर्थः एवं करणीयः। अवगतं वा? इदानीम् अयुण् सूत्रं पश्यामः। अयुण् इति सूत्रमस्ति। अ इ उ इति अनेन क्रमेण वर्णान् उपदिश्य अन्ते नकारम्, अन्ते विद्यमानं नकारम् इतं करोति। कुतः? प्रत्याहारार्थम्। अत्र क्रमेण निर्देशः, क्रमेण वर्णान् उपदिश्य अन्ते नकारमितं करोति इत्यत्र क्रमनिर्देशः तात्पर्यं, न तु सूत्र अथवा वर्णानां स्वरूपबोधनं तात्पर्यम् इति पूर्वमपि उक्तमासीत् मया। अयुण् इति सूत्रे, अत्र सूत्रेण अ इ उ इत्येवं क्रमेण वर्णानां निर्देशे तात्पर्यम् इति क्रमस्य निर्देशः तात्पर्यं, न तु स्वरूपबोधनम् इति अत्र अवगधेयम्। अनेन क्रमेण उपदेशनेन किं किं भवति? अण् इत्यादि सूत्रेषु, अण् ग्रहणेषु सूत्रेषु किं भवति? अकारस्य अनन्तरमेव इकारस्य ग्रहणं भवति, इकारस्य अनन्तरमेव उकारस्य ग्रहणं भवति। इन् ग्रहणेषु अकारस्य त्यागः भवति, इकार उकारयोर्ग्रहणं भवति, अथवा तदनन्तरं वर्णानां ग्रहणं भवति। उक् उक् उगितश्च इति सूत्रे उग् ग्रहणेन अकार इकारयोः त्यागः भवति इत्येवमर्थं तत्र क्रमस्य तत्र अपेक्षा वर्तते। अन्ते स्थितं नकारम् इतं करोति, किमर्थं? प्रत्याहारार्थं। तस्य ग्रहणं भवति एकेन उरण्णरपरः इति अकारेण। अयुण् सूत्रे योऽयम् अकारः वर्तते, तस्य अयुण् सूत्रे योऽयं नकारः वर्तते, क्षम्यतां, नकारः वर्तते, तस्य नकारस्य केन वर्णेन सह प्रत्याहारः क्रियते इति चेत् आदिमेन अकारेणैव सह भवति, न तु इण् इति इकारेण, उण् इति उकारेण वा। केवलस्य इकार उकारयोर्ग्रहणं भवति इण् इति प्रत्याहारे सति, केवलस्य उकारस्य ग्रहणं भवति उण् इति प्रत्याहारे सति। अण् इति प्रत्याहारेण सति अकार इकार उकाराणां त्रयाणां ग्रहणं भवति। अयुण् इति सूत्रेण, अयुण् इति सूत्रे योऽयं नकारः वर्तते, तेन नकारेण, इत्संज्ञकेन नकारेण त्रयाणां प्रत्याहाराणां संभवः वर्तते, संभावना वर्तते। तत्र एकः अण् इति प्रत्याहारः, अकारादारभ्य नकारपर्यन्तं त्रयाणां वर्णानां ग्रहणं। द्वितीयः प्रत्याहारः तावत् इण् इति प्रत्याहारः, उण् इति प्रत्याहारः इति तृतीयः। अण् इण् उण् इति प्रत्याहारत्रयाणां संभावना वर्तते, परन्तु केवलः अण् इति प्रत्याहारस्यैव ग्रहणं करोति सूत्रकारः। अकारादारभ्य नकारपर्यन्तं ये वर्णाः सन्ति, अ इ उ इति त्रयाणां वर्णानां ग्रहणं करोति, तत्रैव सूत्रकारस्य तात्पर्यम्। इण् इति प्रत्याहारः किं नास्ति वा? दृश्यते खलु इण् प्रत्याहारः, इणश्च ढलोपि पूर्वस्थिति कुत्र इण्कोः इत्यादिषु क्वचित् इण् इति प्रत्याहारः वर्तते खलु इति चेत् उच्यते इण् प्रत्याहारः तत्र अस्य नकारस्य नास्ति, लण् इति सूत्रे नकारः वर्तते खलु द्वितीयः, तेन नकारेण सह इण् प्रत्याहारः स्वीकरणीयः इति उच्यते।
अस्तु। एवं च यदि इकार उकारयोर् केवलयोर् इकार उकारयोर् ग्रहणम् अपेक्षितं चेत् तर्हि इण् इति प्रत्याहारः नैव करणीयः वा इति चेत् सूत्रकारः तथा नैव निर्दिशति। यत्र यत्र इकार उकारयोर् ग्रहणम् अपेक्षितं भवति तत्र साक्षात् इकारम् उकारं चैव पठति सूत्रकारः। यथा अजिष्णु धातु भ्रुवां व्योर्यङ्गुवङ्गौ इति सूत्रे युवोः इति इकार उकारयोः एण् निर्देशं कृत्वा सन्धिकार्यं कृत्वा युवोः इति निर्देशं करोति। इकारस्य यणादेशे सति यकारः, उकारस्य यणादेशे सति उकारः, य उ तस्य षष्ठीद्विवचनम् ओः, युवोः इयङ्गुवङ्गौ। अचिष्णु धातु भ्रुवां युवोर्यङ्गुवङ्गौ इति सूत्रनिर्देशेन किं ज्ञापयति सूत्रकारः इति चेत् इण् इति प्रत्याहारः कश्चित् नास्ति, केवलः अण् इति प्रत्याहारः वर्तते, इण् इति प्रत्याहारः नास्त्येव। यदि उकारस्य केवलस्य ग्रहणं कर्तव्यं तर्हि तत्रापि प्रत्याहारनिर्देशं करोति वा इति चेत् तत्र साक्षात् उकारमेव उच्चारयति। उदाहरणार्थम् ओर् गुणः, वर्णान्तस्य भासंज्ञकस्य अङ्गस्य गुणो भवति, तत्र ओर् गुणः इत्येव करोति, गुणः इति नैव निर्दिशति, गुणः गुणः इति नैव वदति सः, उण् इति प्रत्याहारं नैव निर्दिशति, साक्षात् उकारमेव निर्दिशति। अवगतं वा? तो केवलम् एवं च केवलस्य अण् इति प्रत्याहारस्य ग्रहणार्थम् अत्र ऐवण् इति सूत्रे नकारः। इण् प्रत्याहारार्थं वा उण् प्रत्याहारार्थं वा नास्ति नकारः। अत्र केवलस्य अकारेण सह केवलेन अकारेण सह नकारः प्रत्याहारार्थः तत्र उपदिश्यते। अण् इति प्रत्याहारार्थः अयम् अण् इति प्रत्याहारः सर्वत्र अण् प्रत्याहारेण एतेषां त्रयाणां ग्रहणं भवति। अणुदित् सवर्णस्य च प्रत्ययः इति सूत्रमेकं वर्जयित्वा, अणुदित् सवर्णस्य च प्रत्ययः इति सूत्रं वर्तते, तमेकं तस्मिन् सूत्रे यः अण् प्रत्याहारः वर्तते तत्र एकं वर्जयित्वा सर्वत्र विद्यमानानाम् अण् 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 इति सूत्रे विद्यमानानां प्रत्याहाराणां के वर्णाः गृह्यन्ते तत्र इति चेत् ऐवण् इति अ इ उ एते त्रयः वर्णाः एव इति अस्माभिः ग्रहणं कर्तव्यम्। अवगतं वा? इदानीं क्लेशः वर्तते। कः सः क्लेशः इति चेत् ह्रस्वमवर्णं प्रयोगे संवृतं दीर्घप्लुतयोस्तु विवृतत्वम्। योऽयम् अकारः ह्रस्वः अकारः वर्तते लोके, तस्य लोके प्रयोगे यदा गच्छति, पठति, लिखति इत्यादिषु सर्वत्र प्रयोगेषु लोके प्रयुज्यमानः योऽयम् अकारः ह्रस्वः वर्तते सः संवृतगणयुक्तः भवति। दीर्घप्लुतयोः तावत् विवृतत्वं दृष्टं। लोके तथैव व्यवहारः वर्तते। ह्रस्वमवर्णं प्रयोगे संवृतं दीर्घप्लुतयोस्तु विवृतत्वं प्रयुज्यते इति प्रयोगः। अतः दात्वादि धातुः प्रत्ययः प्रकृतिः अथवा यत्र सर्वत्र विद्यमानाः अकाराः सन्ति, ते सर्वे अपि अकाराः कीदृशाः सन्ति? संवृतगणयुक्ताः सन्ति। सर्वत्र अकारः संवृतगुणयुक्तः वर्तते। प्रयोगे लोके विद्यमानः अकारः सः संवृतगुणयुक्तः भवति। इदानीम् अत्र किं भवति? अत्र वाक्यं पश्यन्तु। ह्रस्वमवर्णं प्रयोगे संवृतं दीर्घप्लुतयोस्तु विवृतत्वम्। अत्र संवृतम् अन्यत् विवृतत्वम् इति उभयथा निर्देशं करोति। संवृतशब्दः तावत् भावप्रत्ययान्तः नास्ति, संवृतशब्दे भावप्रत्ययः नास्ति। विवृतत्वम् इत्यत्र भावप्रत्ययः वर्तते। अत्र उभयथा निर्देशं करोति। दृश्यते वा भेदः? ह्रस्वमवर्णं प्रयोगे संवृतं दीर्घप्लुतयोस्तु विवृतत्वम्। अत्र भेदः अवगम्यते वा? संवृतम् इत्यत्र त्वप्रत्ययः नास्ति, संवृतं संवृतत्वम् इति नास्ति, केवलं संवृतं। द्वितीये वाक्ये विवृतत्वम् इति उच्यते, विवृतम् इति नास्ति।
दीर्घप्लुतौ तु विवृतम् इति नोक्तम्। दीर्घप्लुतयोस्तु विवृतत्वम् इत्युक्तम्। ह्रस्वमवर्णं प्रयोगे संवृतं, दीर्घप्लुतौ तु विवृतम् इति वक्तव्ये दीर्घप्लुतयोस्तु विवृतत्वम् इत्युक्तम्। तेन किं ज्ञायते इति चेत् संवृतत्वं विवृतत्वम् इति यदस्ति तत् गुणवचनाः शब्दाः। अतः गुणवचनाः शब्दाः किं भवन्ति? द्रव्यं गुणं च आहुः, द्रव्यमपि आहुः, गुणमपि च आहुः। अवगतं वा? पटस्य शुक्लत्वं, शुक्लः पटः। पटस्य शुक्लत्वम् इत्यस्य को अर्थः? पटस्य शुक्लत्वम् इत्यस्य कः अर्थः भवति? पटस्य शुक्लत्वम् इत्यस्य तत्र सः धर्मः विवक्षितः, प्रधानभूतः शुक्लत्वधर्मः, शुक्लधर्मः। पटशुक्लः, शुक्लः पटः इत्यत्र किं, कः विवक्षितः अर्थः, प्रधानभूतः अर्थः इति चेत् स द्रव्यः अथवा द्रव्यं, द्रव्यं प्रधानतया विवक्षितं भवति। पटस्य शुक्लत्वम् इत्यत्र शुक्लत्वं यदस्ति तत् प्रधानतया विवक्षितं भवति। एवं च शुक्लः, शुक्लः इति शब्दः गुणवचनः, क्वचित् द्रव्ये अपि भवति, क्वचित् गुणे अपि च भवति। द्रव्यम् अपि आहुः, गुणमपि च आहुः। शुक्लादय संवृतादयः शब्दाः उभयवचनाः भवन्ति। द्रव्यं गुणं च आहुः। अत्र संवृतगुणवान् अकारः इत्यर्थः। अत्र ह्रस्वमवर्णं प्रयोगे संवृतम् इत्यस्य को अर्थः? संवृतगुणवान् अकारः भवति, संवृतगुणयुक्तः इत्यर्थः। एवं च एतत् किमर्थं वर्णयति इदानीम् इति चेत् संवृतत्वं विवृतत्वम् इति द्वौ भिन्नौ गुणौ। संवृतगुणः यस्य वर्तते अकारस्य, ह्रस्वकारस्य वर्तते, दीर्घप्लुतयोस्तु स धर्मः नास्ति। दीर्घप्लुतयोस्तु विवृतः इति अन्यः भिन्नः गुणधर्मः। एवं चेत् तर्हि किं भवति? तुल्यासप्रयत्नं सवर्णम् इति सूत्रे एतेषां ह्रस्वकारस्य दीर्घप्लुतयोश्च मध्ये सावर्ण्यं नैव सम्भवति, सवर्णसंज्ञा नैव सिद्ध्यति इति कश्चन दोषः वर्तते। तेषां प्रसिद्ध्यर्थम् इह शास्त्रे विवृतः प्रतिज्ञायते। यदि अयम् अकारः, ह्रस्वः अकारः संवृतः, दीर्घप्लुतौ तावत् विवृतौ, तर्हि एतेषां गुणे भेददर्शनात् किं भवति? ह्रस्वः अकारः दीर्घं न गृह्णाति, दीर्घ अकारः ह्रस्वं न गृह्णाति इति अयं दोषः भवति। कुतः इति चेत् तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रं वर्तते। तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रस्य को अर्थः? तुल्यं, किं तुल्यं? समानं। किं किं समानं स्यात्? स्थानम् अपि च प्रयत्नं। स्थानप्रयत्नौ यस्य वर्णस्य येन वर्णेन सह भवति समानः, तौ किं भवतः मितः परस्परं सवर्णसंज्ञौ भवतः इति सूत्रम्। तुल्यासप्रयत्नं सवर्णं, तुल्यासप्रयत्नं सवर्णम् इति सवर्णसंज्ञायके सूत्रे किं वर्तते? येषां वर्णानां स्थानम् आभ्यन्तरप्रयत्नश्च समानः, तेषामेव परस्परं सवर्णसंज्ञा भवति इति सूत्रार्थः तत्र वर्णितः। येषां वर्णानां स्थानमपि समानं भवति, एतेषाम् उच्चारणे यः प्रयत्नः भवति सः प्रयत्नः च यदि समानः भवति तर्हि तेषामेव परस्परं सवर्णसंज्ञा भवति इति तुल्यासप्रयत्नं सवर्णम् इति सूत्रे सूत्रार्थः। तुल्यासप्रयत्नं सवर्णम् इति सूत्रेण यदि सवर्णसंज्ञा चेत् इष्टा अकार आकारयोः, तर्हि किं करणीयम्? अकारः संवृतगुणयुक्तः, आकारः विवृतगुणयुक्तः। यदि अनयोर्मध्ये सवर्णसंज्ञा इष्टा चेत् भवति, अथवा उभयं विवृतगुणयुक्तं स्यात् अथवा उभयं संवृतगुणयुक्तं स्यात्। अवगम्यते वा? अकारः आकारं गृह्णीयात्, अ इति उच्चारणमात्रेण आ इत्यस्यापि ग्रहणं भवेत्, आ इति प्लुतस्यापि ग्रहणं भवेत् इति चेत् इष्टं भवति, तर्हि अकार आकारयोर्मध्ये सवर्णसंज्ञा
करणीया? यदि सवर्णसंज्ञा भवति तदा एव अणुदितसवर्णस्य च प्रत्ययः इति सूत्रेण तेषां ग्रहणं भवति। सवर्णसंज्ञा येषां वर्तते तेषां सर्वेषां ग्रहणम् अत्र अकारेण करणीयम्। अ इत्युक्ते केवलः अकारः न, अपि तु तेषां सर्वेषां सवर्णानामपि तत्र ग्रहणं कर्तव्यम् इति अणुदितसवर्णस्य च प्रत्यय इति सूत्रस्य अर्थबलात् अस्माभिः ज्ञायते। परन्तु अकारः आकारं तदा एव गृह्णाति यदा अयम् अकारः आकारः च दीर्घप्लुतयोश्च मध्ये समानः प्रयत्नः स्यात्। यदि भिन्नौ प्रयत्नवन्तौ एतौ तर्हि अनयोर्मध्ये सवर्णसंज्ञा नैव सिद्ध्यति। सवर्णसंज्ञा सिद्ध्यर्थम् अत्र किं करोति सूत्रकारः इति चेत् अत्र योऽयम् अकारः वर्तते ऐवुन् सूत्रे अकारः, सः संवृतः यद्यपि लोके तथापि तेषां सावर्ण्यसिद्ध्यर्थम् आकार आकारयोर्मध्ये सवर्णसंज्ञा यथा सिद्ध्येत इत्येवमर्थम् इह शास्त्रे अस्मिन् शास्त्रे एव किं करोति, विवृतः अयम् अकारः विवृतः इति प्रतिज्ञां करोति। अत्र शास्त्रे अत्र सूत्रे योऽयम् अकारः वर्तते सः विवृतः इति रूपेण तत्र प्रतिज्ञां करोति। अत्र अस्माभिः प्रतिज्ञायते योऽयम् अकारः वर्तते अत्र अयवुन् सूत्रे अकारः सः विवृतः अस्मिन् शास्त्रे इति वदति। अवगतं वा? अवगम्यते वा? हरि ओम्। सो तत्र केवल सावर्ण्यार्थं ह्रस्व अकारः दीर्घप्लुतौ मध्ये विवृतः भवति, एवमस्ति न? एवमस्ति। लोके यः अकारः वर्तते ह्रस्व अकारः, उदाहरणार्थं पठति, लिखति, अजः, गजः, एतेषु सर्वेषु अकाराः वर्तन्ते खलु ह्रस्वः। ते सर्वे अकाराः संवृतगुणयुक्ताः सन्ति। तस्य प्रयत्नं संवृतप्रयत्नम्। नाम उच्चारणवेलायां यदा वयं वर्णानाम् उच्चारणं कुर्मः तत्र व्यञ्जनानाम् उच्चारणं कथं भवति? स्पृष्टप्रयत्नं स्पर्शानां, कादयोमावसानाः स्पर्शाः इत्युक्तं। ककारादारभ्य मकारपर्यन्तं यानि व्यञ्जनानि सन्ति क ख ग घ उच्चारणं भवति तत्र स्पृष्टं भवति। तत्र स्पृष्ट्वा उच्चारयति। ट ठ ड ढ न इति उच्चारणवेलायां जिह्वा तत्तत् स्थानं सम्यक् स्पृष्ट्वा आगच्छति। अतः स्पृष्टं प्रयत्नम्। ईशस्पृष्टम् अन्तस्थानां य र ल व इति ये सन्ति वर्णाः तेषाम् ईषत् स्पृष्टं, नाम तादृशं स्पर्शनं न भवति। उदाहरणार्थं र र ट अनयोर्मध्ये भेदः वर्तते। र इति उच्चारणवेलायां तथा न स्पृशति जिह्वा यथा टकार उच्चारणवेलायां स्पृशति मूर्धास्थानं। तकारोच्चारणवेलायां यथा मूर्धां स्पृशति जिह्वा तथा र इति रेफस्य उच्चारणवेलायां तथा न स्पृशति तत्स्थानम्। अतः ईषत् स्पृष्टम् इत्युक्तम्। अन्यत् विवृतम् ऊष्मणां स्वराणां च। तृतीयः प्रयत्नः कीदृशः इति चेत् कण्ठे तस्य विवारः भवति। कण्ठः तावत् विवृणोति, किञ्चित् वैडन् भवति, वैषद्यम् अनुभवामः। कुत्र कण्ठे तावत् विवारः जायते। केषां वर्णानाम् उच्चारणवेलायां? स्वराणाम्। इ उ आ ए ऐ ओ एतेषु वर्णेषु एतेषां वर्णानाम् उच्चारणवेलायां कण्ठे कश्चन विवारः भवति। कण्ठः तावत् विस्तृतो भवति। एवमेव ऊष्मवर्णान् विवृतम् ऊष्मणां स्वराणां च। ऊष्मवर्णाः ये सन्ति शशसः श ष सः एतेषां वर्णानाम् उच्चारणवेलायामपि
कंठे विवारः भवति। सर्वेषां स्वराणां ऊष्मवर्णानां च उच्चारणवेलायां स्पर्शः इति नास्ति, ईशस्पर्शोऽपि नास्ति, अपि तु तृतीयः प्रकारः प्रयत्नः तत्र भवति मुखे, सः कण्ठस्य विवरणं, कण्ठस्य विवरणं भवति। तत्र कण्ठः विवृतो भवति, विस्तृतो भवति। एवमेव ह्रस्वः अकारः एकः वर्तते, अ इति। अ इति एकमात्राकालिकः एकः ह्रस्वः अकारः वर्तते। तस्य उच्चारणं कथं भवति इति चेत् संवृततया भवति। अ इति उच्चारणवेलायां कण्ठः सङ्कुचितः भवति, न तु विस्तृतः भवति। अ आ अ आ अ इति उच्चारणवेलायां कण्ठस्य सङ्कोचः भवति। आ इति उच्चारणवेलायां कण्ठः विस्तृतो भवति। एवं च संवृतगुणयुक्तः अकारः विवृतगुणयुक्तौ दीर्घप्लुतौ खलु। यदि विवृतौ दीर्घप्लुतौ संवृतेन अकारेण कथं सवर्णं गृह्णीयात्? गृह्णीयातां क्षम्यतां, दीर्घप्लुतौ तावत् विवृतौ। ह्रस्वः अकारः संवृतः। यदि ह्रस्वः संवृतः प्रयत्नवान् ह्रस्वः अकारः दीर्घप्रयत्नवन्तौ विवृतप्रयत्नवन्तौ दीर्घप्लुतौ, तर्हि प्रयत्नभेदात् स्थानसाम्ये अपि प्रयत्नभेददर्शनात् अनयोर्मध्ये अकारस्य दीर्घ आकारप्लुतयोश्च मध्ये सवर्णसंज्ञा नैव सिद्ध्यति खलु। अकारस्य उच्चारणं संवृतप्रयत्नेन कृतं, दीर्घप्लुतयोस्तु विवृतत्वं। विवृतत्वं संवृतत्वम् इति भिन्नप्रयत्नत्वात् अकार आकार दीर्घप्लुतयोर्मध्ये किं भवति? ह्रस्वस्य अकारस्य दीर्घप्लुताभ्यां सह सवर्णसंज्ञा नैव सिद्ध्यति। तच्सिद्ध्यर्थं किं कृतम्? एवं कुर्मः, उच्चारणं तावत् ह्रस्वस्य अकारस्य संवृतप्रयत्नेनैव भवति, तथा अपि वयं प्रतिज्ञां कुर्मः, वयम् आरोपयामः। किमिति इति चेत् इह शास्त्रे अयम् अकारः विवृतः इति। लोके संवृतः एव अस्ति, परन्तु इह शास्त्रे विवृतः इति प्रतिज्ञां कुर्मः। प्रयत्न वाले वर्णों का आपस में सवर्ण संज्ञा सिद्ध नहीं हो सकती थी। उसको सिद्ध कराने के लिए सूत्रकार ने यहाँ एक प्रयत्न कर दिया कि यहाँ जो आकार है, अयुगुण में जो आकार है, ये संवृत प्रयत्न वाला नहीं है, ये विवृत है, ऐसा कर देते। अरे अब शंका ये होती है कि अगर यहाँ पर विवृत कर दिया तो लोक में भी उसको विवृत ही प्रयोग हो जाएगा। फिर तो हमने इस शास्त्र से शब्दों का निष्पादन करते हैं हम लोग, शब्दों का जो है हम क्रम जानते हैं कि आकार यहाँ पर हुआ था, यहाँ से आदेश हुआ, उसका विकार इस रूप से हुआ, ऐसे ऐसे करके हम पूरे आकार का जो स्वरूप जानते हैं यहाँ पर। तो यहाँ जो हम परिचित होते हैं शब्दों से,
उसी शब्दों का हम लोक में व्यवहार भी करते हैं। यहाँ रामः शब्द को निष्पन्न करके हम लोक में रामः, देखो भाई ये रामः ये जो है ये प्रथमा विभक्ति में एक वचनांत शब्द है। यहाँ पर राम ये प्रातिपदिक था, उसको सु ऐसे प्रथमा विभक्ति हुआ, प्रथमा विभक्ति हुई, उसमें सु ये प्रत्यय था, उसका रूपांतर करके सारी प्रक्रिया करके उसका रामः ये शब्द हमने निष्पन्न किया है। तो ऐसा ही तो लोक में प्रयोग करते हैं हम लोग, जितने भी वैयाकरण है। तो अगर इस शास्त्र में हम लोग उसको संवृत को विवृत कह देते हैं, तो लोक में भी उसको विवृत ही प्रयोग करना चाहिए फिर सारे वैयाकरणों को, है ना। जितने भी वैयाकरण लोग हैं वो उसको लोक में भी विवृत ही करने लग जाएंगे। तो उसको करने के लिए तस्य प्रयोगार्थम आदि शास्त्रांते प्रत्यापत्ति ही करिष्यते, उसको शास्त्र के द्वारा सबसे अंत में क्या करते हैं, प्रत्यापत्ति कर देते हैं। देखिए जब प्रक्रिया में तो हमें उसको संवृत माना था, संवृत को विवृत प्रतिज्ञान किया था, परंतु जब हम उसको लोक में प्रयोग करेंगे तब उसको विवृत करके उसका प्रयोग करेंगे। शास्त्र प्रक्रिया दशायां किं कृतम् अस्माभिः, इदम् अयम् अकारः संवृतगुणयुक्तः सः विवृतः इति प्रतिज्ञा कृतः। प्रयोगदशायां तावत् पुनः विवृतं कृत्वा तस्य प्रयोगः अर्थं तत्र निष्कासः क्रियते। एवम् अवगतं वा? तस्य प्रयोगार्थम् अत्र शास्त्रे अकारस्य आकार आकारयोर्मध्ये सवर्णसंज्ञा यथा सिद्ध्येत इत्येवमर्थम् अत्र शास्त्रे विवृतत्वम् उक्तं शास्त्रप्रक्रियार्थमेव। उदाहरणार्थं यदि अत्र पश्यामः देव आलयः इति वर्तते, देव आलयः इत्यत्र किं भवति, देवालयः इति इष्टं सिद्धम्। इष्टं रूपं किं, देवालयः। देवालयः कदा सिद्ध्यति, यदा अत्र अकस्सवर्णे दीर्घः इति सूत्रं सञ्चरति। अकस्सवर्णे दीर्घ इति सूत्रसञ्चारस्य अनन्तरं देवालयः इति सिद्ध्यति। जानन्ति खलु भवन्तः देवालयः कथं भवति इति? देव इत्यत्र अकारः वर्तते, आलयः इत्यत्र आकारः वर्तते, अनयोर्मध्ये अकस्सवर्णे दीर्घः इति सूत्रं सञ्चरति। एवमेव खलु? अकस्सवर्णे दीर्घः कदा भवति, यदि मित्रसावर्ण्यम् अस्ति तर्हि। सावर्ण्यं भवति चेत् सवर्णे अचि परतः, अकः सवर्णे अचि परतः, अकः उत्तरस्य सवर्णे अचि परतः पूर्वपरयोः स्थाने दीर्घः एकादेशः भवति इति सूत्रार्थः खलु। इदानीं देवः इत्यत्र अकारः कीदृशः, संवृतगुणयुक्तः। आलयः इत्यत्र अकारः कः, विवृतः आकारः दीर्घः। संवृत अकारस्य दीर्घेण विवृतेन आकारेण सह सावर्ण्यम् अस्ति वा, नास्ति। यदि सावर्ण्यं नास्ति चेत् तर्हि कथम् एकादेशः भवति, नैव सिद्ध्यति। अतः सावर्णसिद्ध्यर्थं किं कृतम्, अत्र शास्त्रे योऽयं देव इत्यत्र ह्रस्वः अकारः सोऽपि विवृतः इति प्रतिज्ञां कुर्मः। आलयः इत्यत्र आकारः स तु विवृतः एव अस्ति स्वयं, परन्तु देवः इत्यत्र योऽयम् अकारः सः संवृतः अपि किं कुर्मः, तं विवृतं कुर्मः। अयम् अकारः विवृतः अस्ति इति प्रतिज्ञां कुर्मः। तेन किं भवति, अयं देव इत्यत्र योऽयम् अकारः सोऽपि विवृतः, आलयः इत्यत्र आकारः सोऽपि विवृतः, विवृतः इति कृत्वा उभयोर्मध्ये सावर्ण्यं सिद्ध्यति। अतः अवर्णात् अथवा अकः उत्तरस्य सवर्णः अचि, सवर्णे अचि इति आकारः सवर्णसंज्ञकः भवति। इदानीं तेन एकादेशः सिद्ध्यति, देवालयः इति इष्टं सिद्धं भवति। इदानीम् अस्माभिः किं ज्ञातम् इति चेत् ह्रस्वः अकारः अस्मिन् शास्त्रे विवृतः इति। तर्हि विवृतः एव सर्वत्र प्रयोगः भवति वा, विवृतरूपेण एव प्रयोगः भवति वा, इदानीं पठति इति पश्यामः। तर्हि यः पठ इति धातुं गृह्णाति, शकारं शप् इति प्रत्ययं करोति, ति इति प्रत्ययं करोति, वैयाकरणः एवमेव करोति सः। वैयाकरणः कथं शब्दान् प्रयोगं करोति, पठति धातुः कर्तरि शप् इति शप् प्रत्ययः,
ति इति तिङ् विभक्तिः इति कृत्वा सर्वं पठति इति कृत्वा शब्दं करोतु। इदानीं पठति इति शब्दप्रयोगवेलायां वैयाकरणः किं चिन्तयति? अरे पठति इति धातुः मध्ये पकारोत्तर अकारः यः आसीत् सः विवृतगुणयुक्तः। कुतः? अस्मिन् शास्त्रे अस्माभिः विवृतः ह्रस्वकारः विवृतः प्रतिज्ञायते इति। अयं पठति इत्यत्र अकारः विवृतः, थकारोत्तरः अकारः सोऽपि विवृतः, एवं पठति इत्यत्र यो द्वौ अकारौ स्तः तौ विवृतौ इति वदति। तर्हि तस्य मनसि इयं या बुद्धिः वर्तते सा दुष्टा एव। कुतः इति चेत् लोके संवृतः एव अकारः, तदपि साधनीयम् अस्माभिः। शास्त्रप्रवृत्त्यर्थं शास्त्रे अकार आकारयोर्मध्ये सावर्ण्यसिद्ध्यर्थं विवृतत्वं प्रतिज्ञातं। तर्हि लोके कथं भवेत् तस्य इति चेत् तस्य प्रयोगार्थं पुनः किं करोति सूत्रकारः? तस्य अन्ते, शास्त्रस्य अन्ते किं करोति? अ इति सूत्रं निर्दिशति, अ इति सूत्रं करोति सूत्रकारः। तेन किं भवति? अत्र शास्त्रे योऽयम् अकारः वर्तते विवृतगुणयुक्तः, सः पुनः संवृतत्वेन लोके प्रयोगार्हं लभते। तस्य शास्त्रे किं करणीयम्? अकारादारभ्य ऐवण् इति सूत्रे अकारादारभ्य अ इति सूत्रे अकारेण तस्य शास्त्रस्य समाप्तिमपि अकारेण करोति, अकारादारभ्य अकारेण समापयति। अयम् अकारः योऽयं वर्तते शास्त्रे विवृतगुणयुक्तः यथा ऐवण् इति सूत्रे प्रतिज्ञातः, स शास्त्रस्य अन्ते किं करोति सूत्रकारः? पुनः संवृतं भवति। एतावत्पर्यन्तं शास्त्रप्रक्रियापर्यन्तं शास्त्रे प्रक्रियार्थम् अस्माभिः सावर्ण्यसिद्ध्यर्थम् अस्माभिः अकारस्य विवृतत्वं प्रतिज्ञातम्। इदानीं पुनः लोके संवृतरूपेण अकारस्य प्रयोगः भवतु इति प्रत्यापत्तिं करिष्यति। तस्य प्रयोगार्थम् अ इति शास्त्रान्ते प्रत्यापत्तिः करिष्यते। प्रत्यापत्तिः पुनः स्वरूपे संस्थापनं। प्रत्यापत्तिः इत्युक्ते पुनः यत् स्वरूपं तस्य पूर्वमासीत् तस्य विकारस्य अनन्तरं पुनः स्वरूपे संस्थापनं प्रत्यापत्तिः। यद्रूपं शब्दस्य आसीत् पूर्वं तस्मिन्नेव रूपे पुनः प्रतिष्ठापनं यदस्ति तस्य प्रत्यापत्तिः इति शब्दस्य अर्थः। तस्य प्रयोगार्थम् अ इति शास्त्रान्ते प्रत्यापत्तिः करिष्यते। तस्य विवृतगुणयुक्तस्य अकारस्य शास्त्रान्ते पुनः प्रत्यापत्तिः इत्युक्ते संवृतत्वप्रतिज्ञानं करिष्यते। एवं च लोके पुनः प्रयुज्यमानः अकारः संवृतः भवति। तर्हि एतत् सर्वं कथं सिद्धं भवति? एतत् सर्वम् असिद्धकाण्डे वर्तते। असिद्धकाण्डः इति कश्चन भागः वर्तते, असिद्धं काण्डम् इति, पूर्वत्रासिद्धम् इति। तत् अग्रिमकक्षायां ग्रहीतुं शक्यते वा? तर्हि पूर्वत्रासिद्धं भवद्भिः पठितं वा पूर्वं? तद् पूर्वत्रासिद्धम् इति यत् असिद्धं काण्डम् एकमस्ति, तस्य स्वरूपं भवद्भिः ज्ञातमिति मन्ये। भवन्तः जानन्ति वा पूर्वत्रासिद्धम् इति प्रकरणं कथं सञ्चलति इति? तर्हि असिद्धकाण्डे उक्तत्वात् पुनः किं भवति? शास्त्रदृष्ट्या तत्र अकारः विवृतः एव भवति, परन्तु लौकिके प्रयोगे तस्य संवृतत्वं सिद्धं भवति। इदं सूत्रम् अ इति सूत्रं तावत् सर्वस्य शास्त्रस्य कृते असिद्धं भवति। शास्त्रं किं पश्यति? ऐवण् इति सूत्रं पश्यति, अ इति सूत्रं नैव पश्यति। ऐवण् सूत्र में जो आकार है उसको हमने विवृत कह दिया कि इस शास्त्र में जितने भी आकार हैं वो सारे विवृत हैं, ऐसे कह दिया। उसके बाद शास्त्र के अंत में एक अ सूत्र का निर्देश करके, तो इस शास्त्र क्या समझा इस पूरे शास्त्र ने? क्योंकि ऐवण् सूत्र में आकार विवृत है, तो हम जितने भी आकार का हम एक आदेश या उसका जो भी विकार करेंगे उसको विवृत समझकर करेंगे, इस भाव से सारे सूत्र प्रवृत्त हुए। ये सारे सूत्रों को ये जानकारी नहीं है कि अंत में एक अ सूत्र बनने वाला है, जो ये सारे अकारः विवृतः अस्मिन् शास्त्रे।
लोके तावत् पुनः संवृतः। इदं शास्त्रं किं पश्यति, इदं सर्वं कृत्स्नमपि शास्त्रम् अकारं विवृतत्वेन पश्यति। इदं शास्त्रं नैव जानाति यत् अ इति सूत्रम् अन्ते वर्तते इति। अ इति सूत्रे अ इति सूत्रेण शास्त्रे विद्यमानः अकारः पुनः शास्त्रे विद्यमानः अकारः पुनः संवृतः जायते इति अ इति सूत्रम् इदं शास्त्रं नैव जानात्येव। कुतः इति चेत् असिद्धकाण्डे पठितत्वात्। अ इति सूत्रं शास्त्रस्य अन्ते पठित्वा किं करोति सूत्रकारः, शास्त्रस्य शास्त्रे योऽयम् अकारः वर्तते सः सर्वथा विवृतमेव भावयतु अकारं, परन्तु लौकिके प्रयोगे पुनः संवृतः स्यात् इत्येवं कृत्वा प्रत्यापत्तिं कृत्वा शास्त्रान्ते सूत्रकारः अ इति सूत्रं निर्दिशति। एवं च असिद्धकाण्डे पठितत्वात् कृत्स्नं शास्त्रं प्रति तस्य असिद्धत्वात् शास्त्रीयेषु कार्येषु अयं विवृतः एव न तु संवृतः। संवृताभावे विवृतः इति कृत्वा सर्वत्र शास्त्रे अकारः आकारयोर्मध्ये सवर्णसंज्ञासिद्धिर्भवति। इष्टकार्यं सर्वत्र इष्टानि कार्याणि सर्वाणि सिद्ध्यन्ति। अतः एतच्च सूत्रकारेण ज्ञापितम् अ इति विवृतम् अनुद्य संवृतो अनेन विधीयते इति दीक्षितकाराः अपि कौमुदी मध्ये एवमेव सूत्रम् आरचयन्ति, सूत्रार्थं रचयन्ति। एवञ्च अयवन् सूत्रे योऽयम् अकारः वर्तते सः विवृतः, इदं स्पष्टम् अस्माभिः मनसि निधाय इदं शास्त्रं पठनीयम्। अयवन् सूत्रे अकारः यः वर्तते सः विवृतगुणयुक्तः, संवृतः न। अवगतं वा? अयवन् सूत्रे अकारः विवृतः इत्युक्ते जातिपक्षे अपि व्यक्तिपक्षे अपि अत्वजातिं यदि निर्दिशति तर्हि विवृतगुणयुक्तम् अत्वजातिं निर्दिशति। व्यक्तिं पश्यामश्चेत् सर्वेषां पठति लिखति एतेषु सर्वे विद्यमानानाम् अकाराणां प्रतिरूपम् अथवा प्रातिनिध्यं यद् वदति अथवा अनुकरणरूपं योऽयम् अनुकरणरूपः अकारः योऽयं वर्तते सः अनुकरणरूपः अकारः कीदृशः वर्तते, विवृतगुणयुक्तः वर्तते। इस शास्त्र में अयवुण सूत्र में जो आकार है वो विवृत गुणयुक्त वाला है, तो इसी का हम पूरे शास्त्र में व्यवहार करेंगे। इसी आकार का हम पूरे शास्त्र में व्यवहार करेंगे जो विवृत गुणयुक्त वाला है। अवगतम वा? हाँ, तो हम इस कक्षा को यहाँ पर वर्ग को यहाँ पर समापित कर दें। कुछ प्रश्न पूछना हो तो आप पूछ सकते हैं। प्रश्न नहीं सर, एक व्यवहार का उदाहरण अगर हम लेते हैं कि कोई व्यवहार में ऐसा कोई आदमी है जो सब लोगों के साथ बहुत अच्छी तरह से व्यवहार करता है, लेकिन उसका काला धंधा चल रहा है, तो जब वो करता है तो वो काले कपड़े पहनता है और जब बाहर आता है तो सफेद कपड़े पहन के बाहर आता है। ऐसा ही कुछ ये के जैसा लग रहा है। बिल्कुल बिल्कुल बिल्कुल, क्योंकि वो अपने काले धंधे का जब व्यवहार करता है उसका स्वरूप अलग ही होता है। अलग है। वो जब काले धंधों का व्यवहार करता है उसके जो व्यवहार करने वाले लोग जो होते हैं उसके अंदर, हाँ। तो उनके लिए वो अच्छा आदमी नहीं दिखता, वो उनके लिए वो अपने ही स्वभाव वाला दिखता है। तो काले धंधे जो करते हैं तो उनके समक्ष वो काला धंधा ही, वो काले धंधा करने वालों के जैसे ही व्यवहार करता है। हाँ, लेकिन शास्त्र की प्रक्रिया जो है वो काले धंधे समान नहीं है, ये बिल्कुल ही तुलना समान नहीं है, लेकिन फिर भी जस्ट टू गेट आइडिया। जी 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 सही है। तो ये थैंक यू सर। ये आरोपण क्रिया हमने, ताकि हमें यहाँ सवर्ण संज्ञा की सिद्धि चाहिए। ये यहाँ सवर्ण संज्ञा होती तो सारे प्रक्रिया जो है उसमें सुलभ होता है, क्योंकि आकार जो है, क्योंकि आकार निर्देश जो किया है उन्होंने सूत्रकार ने, वो आकार जो है वो लोक में समृद्ध गुणयुक्त वाला है, जो तुल्यास प्रयत्न सवर्ण से तुलना नहीं हो सकती उसकी, या उससे ग्रहण नहीं हो पाता, तो उसको ग्रहण करने के लिए सूत्र इतनी बार पढ़ा हुआ है, लेकिन आज जो आपने समझाया है वैसे नहीं समझ पाए थे। एक्चुअली राइटली सेड।
जी धन्यवाद आयवन सर। सूत्र को जी आयवन आज सूत्र का एकदम एक बराबर से समझा। धन्यवाद धन्यवाद। आयवन सूत्र का ये महत्व है उसका। जी अस्तु, धन्यवाद। अगला धन्यवाद। वर्ग जो है वो बुधवार धन्यवाद। होगा। हाँ, हाँ, बुधवार करेंगे। आम ठीक है, धन्यवाद। धन्यवाद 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 नमांसि। धन्यवादः। राम राम। राम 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 राम। राम राम महोदय, धन्यवादः।